श्री सदाशिवकवचस्तोत्रम् श्रीदेवी उवाच भगवन् देवदेवेश सर्वाम्नाय प्रपूजित सर्वं मे कथितं देव कवचं न प्रकाशितं प्रासादाख्यस्य मन्त्रस्य कवचं मे प्रकाशय सर्वरक्षाकरं देव यदि स्नेहोऽस्ति मां प्रति। श्रीभगवानुवाच प्रासादमन्त्रकवचस्य वामदेव ऋषिः पङ्क्तिश्छन्दः सदाशिवो देवता सकलाभीष्टसिद्धये जपे विनियोगः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो हर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुष पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेवा पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कण्ठे यो धारयेदेतत् कवचं मत्स्वस्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीम् अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचित् भक्ति यदिच्छेदात्मनो हितं यो अर्चेद्गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो हर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुष पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेवा पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक्
इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कंठे यो धारयेदेतत् कवचं मत्स्वस्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद्भक्ति यदिच्छेदात्मनोहितं यो अर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो हर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुष पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेवा पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कंठे यो धारयेदेतत् कवचं मत्स्वस्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद्भक्ति यदिच्छेदात्मनोहितं यो अर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ
कंठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुष पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेव पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कंठे यो धारयेदेतत् कवचं मत्स्वस्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद्भक्ति यदिच्छेदात्मनो हितं यो अर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कंठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो ह्यर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुष पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेव पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कंठे यो धारयेदेतत् कवचं मत्स्वस्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे
तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचित् भक्ति यदिच्छेदात्मनो हितं यो वर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कंठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो हर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुषा पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेवा पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कंठे यो धारयेदेतत् कवचं मत्स्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचित् भक्ति यदिच्छेदात्मनो हितं यो वर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कंठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो हर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुषा पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेवा पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातः काले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कंठे यो धारयेदेतत् कवचं मत्स्वरूपकं
युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीम् अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद्भक्ति यदिच्छेदात्मनो हितं यो अर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कंठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो हर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुष पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेवा पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कण्ठे यो धारयेदेतत् कवचं मत्स्वस्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीम् अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद्भक्ति यदिच्छेदात्मनो हितं यो अर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कंठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो हर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु
तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुष पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेवा पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कंठे यो धारयेदेतत् कवचं मत्स्वस्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचित् भक्ति यदिच्छेदात्मनो हितं यो अर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो हर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुष पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेवा पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कंठे यो धारयेदेतत् कवचं मत्स्वस्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचित् भक्ति यदिच्छेदात्मनो हितं यो अर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः शिरो मे सर्वदा पातु
प्रासादाख्यः सदाशिवः षडक्षरस्वरूपो मे वदनं तु महेश्वरः पंचाक्षरात्मा भगवान् भुजौ मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा आश्यं रक्षतु मे सदा बटमूलं समासीनो दक्षिणामूर्तिरव्ययः सदा मां सर्वदः पातु षड्विषाणस्वरूपधृक् द्वाविषाणात्मको रुद्रो दक्षिणः परिरक्षतु त्रिवर्णात्मा नीलकण्ठ कंठं रक्षतु सर्वदा चिन्तामणिर्बीजरूपो हर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्प्रदायकः एकाक्षरस्वरूपात्मा कूटव्यापी महेश्वरः मार्तण्डभैरवो नित्यं पादौ मे परिरक्षतु तुम्बुराख्यो महाबीजस्वरूपः त्रिपुरान्तकः सदा मां रणभूमौ च रक्षतु त्रिदशाधिपः ऊर्ध्वमूर्ध्वानमीशानो मम रक्षतु सर्वदा दक्षिणाशं तत्पुरुष पायान्मे गिरिनायकः अघोराख्यो महादेव पूर्वाश्यं परिरक्षतु वामदेवा पश्चिमाश्यं सदा मे परिरक्षतु उत्तराश्यं सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातःकाले पठेद्यस्तु स्वभीष्टं फलमाप्नुयात् पूजाकाले पठेद्यस्तु कवचं साधकोत्तमः कीर्तिर्श्रीकान्तिमेधायु सहितो भवति ध्रुवं कंठे यो धारयेदेतत् कवचं मत्स्वस्वरूपकं युद्धे च जयमाप्नोति द्यूते वादे च साधकः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे देवा मनुष्या गन्धर्वा वस्यास्तस्य न संशयः कवचं शिरसा यस्तु धारयेद्यतमानसः करस्थास्तस्य देवेशि अणिमाष्टद्यसिद्धयः भोर्जपत्रे त्विमां विद्यां शुक्लपक्षेण वेष्टितां रजतोदरसंविष्टां कृत्वा वा धारयेत्सुदे सम्प्राप्य महतीं लक्ष्मीं अन्ते मध्ये हरूपभाक् यस्मै कस्मै न दातव्यं न प्रकाश्यं कदाचन शिष्याय भक्तियुक्ताय साधकाय प्रकाशयेत् अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचित् भक्ति यदिच्छेदात्मनो हितं यो वर्चेत् गन्धपुष्पाद्यैः कवचं मन्मुखोदितं तेनार्चिता महादेवी सर्वे देवा न संशयः इति श्रीभैरवतन्त्रे श्रीसदाशिवकवचं सम्पूर्णम्।